द्वादशस्कन्धः अथ षष्ठोऽध्यायः रागं नादनामक्रिया। सूत उवाच एतन्निमिष्य मुनिना विहितं परीक्षित् व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलमुपश्रुत्य नतेन मूर्ध्ना बद्धाञ्जलिः तमिदमाह स विष्णुरातः। राजोवाच सिद्धोऽस्मि अनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरिः न अत्यद्भुतमहं मन्ये महताम् अच्युतात्मनाम् अज्ञेषु तापतप्येषु भूतेषु यदनुग्रहः पुराणसंहितामेताम् अश्रूष्प भवतो वयम् यस्यां खलुत्तमश्लोकः भगवान् अनुवर्ण्यते भगवन् तक्षकादिभ्यः मृत्युभ्यो न बिभेम्यहम् प्रविष्टः ब्रह्मनिर्वाणम् अभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मण्ड वाचं यच्छाम्यधोक्षजे मुक्तकामाशयं चेतः प्रवेश्यं सृजाम्यसून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं। सूत उवाच इत्युक्तः तमनुज्ञाप्य भगवान् बादरायणिः जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षिदपि राजर्षिः आत्मन्यात्मानमात्मना समाधाय परं दद्यौ अस्पन्दातुर्यथा तरुः प्राकूले बर्हिष्यासीनः गङ्गाकूलौदन्मुखः ब्रह्मभूतो महायोगी निस्सङ्गः छिन्न संशयः तक्षकः प्रहीतो विप्राः क्रुद्धेन द्विजसूनुना हन्तु कामो नृपं गच्छन् ददर्शपति काश्यपम् तं तत्पयित्वा द्रविणैः निर्वर्त्य विषहारिणौ द्विजरूप प्रतिच्छन्नः कामरूपः अदशन् नृपम् ब्रह्मभूतस्य राजर्षेः देहो हि गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनाम् आहाकारो महानासीत् भुविखे दिक्षु सर्वतः विस्मिताय भवन् सर्वे देवासुरनरादयः देवदुन्दुभयो नेदुः गन्धर्वाप्सरसो जिगुः पवृषुः पुष्पवर्षाणि बुधाः साधुवादिनः जनमेजयस्व पितरं श्रुत्वा तक्षकभक्षितं यथा जुहाव संक्रुद्धः नागान् सत्रे सखद्विजैः सर्पसत्रे समिद्धाग्नौ दह्यमानान् महोरगान् दृष्ट्वेन्द्रं भयसंविग्नः तक्षकः शरणं ययो अपश्यन् तक्षकं तत्र राजा परीक्षितो द्विजान् उवाच तक्षकः कस्मात् न दह्येतोरगादमः तं गोपायति राजेन्द्र चक्र शरणमागतम् तेन संस्तम्भितः सत्पः तस्मान्नाग्नौ पतत्यसौ परीक्षित इति श्रुत्वा प्राहर्द्विज उदारधीः सहेन्द्रः तक्षको विप्रानाग्नौ किमिति पात्यते तच्छ्रुत्वा विप्राः सहेन्द्रं तक्षकं मके तक्षकासु पदस्वेग सहेन्द्रेण मरुत्पदा इति ब्रह्मोतिकाक्षेपैः स्थानात् इन्द्रः प्रजानितः बभूव सम्भ्रान्तमतिः सविमानस्य तक्षकः तं वदन्तं विमानेन सह तक्षकमम्बरात् विलोक्याङ्गीरसस्प्राह राजानं तं बृहस्पतिः नैष त्वया मनुष्येन्द्र वदमर्हति सत्पराट् अनेन वीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोः गतिस्वेनैव कर्मणा राजन्ततोऽन्यो नान्यस्य प्रदाता सुखदुःखयोः सर्पचौराग्निविद्युभ्यः क्षुद्रव्याधादिभिर्नृप पञ्चत्वं मृच्यते जन्तुः भुङ्क्त आरब्ध कर्म तत् तस्मादत्रमिदं राजन् संस्थीयेताभिचारिकम् सर्पानागसो दग्धा जनै दृष्टं हि भुज्यते। सूत उवाच इत्युक्तः सततेत्याह महर्षेर्मानयन्मजः
सर्पदत्रादुपरतः पूजयामास वाक्पतिम् सैषा विष्टो महामाया वाद्यया लक्षणायया मुह्यन्ति यस्यैवात्मभूता भूतेषु गुणवृत्तिभिः न यत्र दम्भेत्यभया विराजिता मायात्मवादे सकृत् आत्मवादिभिः न यद्विवादो विदितस्तदाश्रयः मनश्च सङ्कल्प विकल्पवृत्ति यत् न यत्र सज्जं सितोभयोपरम् श्रेयश्च जीवः त्रिभिरन्वितस्त्वहम् तदेतदुत्सादितवाद्यबाधकम् निषिध्यजोर्मेन् विरमेत् स्वयं मुनिः परं पदं वैष्णवमामनन्ति यत् परं पदं वैष्णवमामनन्ति तद् यन्नेति नेत्येत्यदुत्सृशिक्षवः विसृज्य दौरात्म्यम् अनन्यसौहृदा हृदोपगुह्यावसितं समाहितैः त एतदधिगच्छन्ति विष्णोर्यत्परमं पदम् अहं ममेति दौर्जन्यं न येषां देहनयजम् अधिवादान्ति दिक्षेत नावमन्येत कञ्चन न चेवं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय कुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहितामध्यगामिनाम् शौनक उवाच पैलादिभिर्व्यासशिष्यैः वेदाचार्यैः महात्मभिः वेदाश्च कथिताव्यस्ताय तत्सौम्याभिदेहिनः सूत उवाच समाहितात्मनो ब्रह्मणः परमेष्टिनः विद्याकाशादभून्नादः वृत्तिरोधाद्विभाव्यते यदुपासनया ब्रह्मण्य योगिनः मलमात्मनः द्रव्यक्रियाकारकाख्यं धूत्वा यान्त्य पुनर्भवम् ततो भूत्रिविदोङ्कारः यो व्यक्तप्रभवस्पराट् यत्तल्लिङ्गं भगवतः ब्रह्मणः परमात्मनः शृणोति एवं स्फोटम् सुप्तस्रोत्रे च शून्यदृक् येन वाग्युज्यते यस्य व्यक्तिराकाश आत्मनः स्वधाम्नः ब्रह्मणः साक्षात् वाचकः परमात्मनः स सर्वत्र मन्त्र उपनिषदे वेदबीजं सनातनम् तस्य यागन्त्रयो वर्णाकाराध्या भृगुद्वः धार्यन्ते यस्त्रयो भावा गुणनामार्थवृत्तयः ततोऽक्षरसमाम्नायम् असृजत् भगवानजः अन्तस्तूष्पस्परस्पर्श हस्पदीर्घादिलक्षणम् तेनासौ शशुरो वेदान् चतुर्भिः वदनैर्विभुः सव्याहृतिकान् सोऽङ्कारांश्चातुर्होत्र विवक्षया पुत्रानद्यावयत्तांस्तु ब्रह्मर्षीणां ब्रह्मकोविदान् ते तु धर्मोपदेष्टारः सुपुत्रेभ्यः समादिशन् ते परम्परया प्राप्ताः दत्तिच्छैः तदव्रतैः चतुर्गेष्पदस्भ्यस्ताद् द्वापरादौ महर्षिभिः क्षीणायुष क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यस्यन् हृदिस्ताच्युतचोदिताः अस्मिन्नप्यन्तरे ब्रह्मण्य भगवान् लोकभावनः ब्रह्मेशाद्ये लोकपालैः याचितो धर्मगुप्तये पराशरात् सत्यवत्याम् अंशांशकलया विभुः अवतीर्णो महाभाग वेदं चक्रे चतुर्विधम् ऋग् अथर्वयजुस्साम्नां राशीन् उद्धृत्य वचः चतस्रः संहिताः चक्रे मन्त्रैः मणिगणा इव तासां स चतुरः शिष्यान् उपाहूय महामतिः एकैकां संहिता ब्रह्मण्य एकैकस्मै ददौ विभुः पैलाय संहितामाद्यां वक्वृजाख्यामुवाचः वैशम्पायन संज्ञाय निगदाख्यं यजुर्गणम् साम्नां जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गिरसीं नाम स्वशिष्याय सुमन्तवे पैलस्वसंहिताम् ऊचेन्द्रः प्रमितये मुनिः बाष्कलाय च सोऽप्याः शिष्येभ्यः संहितां स्वकाम् चतुर्धा व्यस्य बोध्याय याज्ञवल्क्याय भार्गव पराशरायाग्निमित्रे इन्द्रः प्रमितिरात्मवान् अद्यापयत् संहितां स्वामाण्डूकेयं ऋषिं कविम् तस्य शिष्यो देवमित्रः सौभर्यादिभ्य ऊचिवान् शाकल्यः तत्सुतस्वां तु पञ्चदा व्यस्य संहिताम् वास्यमुत्कलशाली गोखल्यः शिरेष्वधात् जातो कर्ण्यस्य तच्छिष्यः सनिरुक्तां सुसंहितां बलाकपैजवैतालविरजेभ्यो ददौ मुनिः बाष्कलिः प्रतिशाखाभ्यो बालकिल्याख्य संहितां चक्रे बालाय निर्भज्य कासारश्चैव तां ददुः वक्तृचा संहिता केतायैर्ब्रह्मर्षिभिर्धृताः
श्रुत्वैतच्छन्दसा व्यासं सर्वपापैः प्रमुच्यते वैशम्पायन शिष्या वै चरकाद्वर्यवो भवन् यच्चेरुर्ब्रह्महत्यां क्षपणं स्वगुरोर्व्रतं याज्ञवल्क्यस्य तच्छिष्ये आहाहो भगवन् कियत् सरितेन अल्पसाराणां सदिष्येऽहं सुदुश्चरम् इत्युक्तः गुरुरप्याह कुपितः याह्यलं त्वया विप्रावमन्त्र्या शिष्येन मदधीतं तिजाश्विते देवरातसुतः छत्तित्वा यजुषां गणम् ततो गतौ च मुनयः ददृशस्तान् यजुर्गणान् जोंशितित्तिरा भूत्वा तल्लोलुपतया ददुः तैत्तिरेया इति यजुः शाखा आसन् सुपेशलाः याज्ञवल्क्यस्ततो ब्रह्मण्य छन्दांसि अधिगवेशयन् गुरोः अविद्यमानानि सुपतस्तेऽर्कमीश्वरम् याज्ञवल्क्य उवाच ओम नमो भगवते आदित्याय अखिल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूतनिकायानां ब्रह्मादिस्तंभ पर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिन अव्यवदीयमानः भवानेक एव क्षणलवनिमेषावयव उपचित संवत्सरगणेन उपाम आदान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुदर्शभ सवितरदः तपत्यम् अनुसवनम् अहरः आम्नाय विधिन उपतिष्ठमानानाम् अखिल दुरित विजिन बीजावभर्जन भगवतः समभिधीमहि तपन मण्डलो य इह वाव तिरचर निकराणां निज निकेतनानां मन इन्द्रियासु गणात्मनः स्वयं आत्मान्तर्यामी प्रचोदयति य एवेमं लोकम् अतिकराल वदनान्धकार संख्याजगरग्रहगिलितं मृतकमिव विचेतनमवलोक्य अनुकम्पया परमकारुणिक ईक्षयैव उत्थाप्य अरहरमुसवनं श्रेयसी स्वधर्माख्य आत्मावस्थे प्रवर्तयति अवनिपतिरिव साधूनां वयं मुदीरयन् नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अतः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरुभिः वन्दितम् अहमहम् अयातयाम यजुक्काम उपसरामीति सूत उवाच एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजूंश यातयामानि मुनयेदात्प्रसादितः यजुर्भिरकरोच्छाका दशपञ्चशतैर्विभुः जगृहुर्वाजसंयुक्ताः कान्वमाध्यन्दिनादयः जैमिने सामगस्यासीत् सुमन्तुः तनयो मुनिः सुन्वादो दत्सुतस्तस्यामाभ्य सुन्वान्तो तत्सुतस्ताभ्याम् एकैका प्रागसंहिताया सुकर्मा चापि तच्छिष्यः सामवेद तरुर्महान् सहस्रसंहिता भेदं चक्रे साम्नां ततो द्विजः हिरण्यनाभः कौसल्यः पोष्यञ्जिश्च कुरुकर्मणः शिष्यो जगृगुश्चान्य आवन्त्यो ब्रह्मवित्तमः उदीच्या सामगा शिष्यासन् पञ्चशतानि वै पौष्यञ्ज्यावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते लौगाक्षिमाङ्गलिकुल्यः कुसीदः कुक्षिरेव च पौष्यञ्जि शिष्या जगृगुः संहितास्ते शतं शतं कृतो हिरण्यनाभस्य 24 संहिताः शिष्य ऊचे सुशिष्येभ्यः शेषा आवन्त्य आत्मवान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे वेदशाखा प्रणयनं नाम 6ोऽध्यायः। श्री अरगे नमः श्री अरगे नमः श्री अरगे नमः। गोपिका जीवनस्मरणं गोविंद गोविंद। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।